महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षित। भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणी। कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः। महापाशुपतास्त्राग्निर्दग्धासुरसैनिका। कामेश्वरास्त्र निर्दग्ध सफण्डासुरशून्यका। ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभव। हरनेत्राग्निसन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कज। कण्ठाधः कटिपर्यन्त मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्न कट्यधोभागधारिणी।